ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಬುಧವಾರ. ಯಾಕಂದ್ರೆ ಇವತ್ತು ಆಷಾಢ ಮಾಸದ ಕೊನೆಯ ಬುಧವಾರದ ದಿನ ಕರ್ಕ ಸಂಕ್ರಾಂತಿ ಬಂದಿದೆ. ಜೊತೆಗೆ ಇವತ್ತು ಶೋಭಾನ ಯೋಗವೂ ಬಂದಿದೆ. ಆಷಾಢ ಮಾಸದಲ್ಲಿ ಶ್ರೀ ವಿಷ್ಣು ದೇವರನ್ನು ಹಾಗೂ ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿಯನ್ನು ಆರಾಧಿಸಬೇಕು. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ಹಾಗೂ ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಅವತಾರರಾದ ಶ್ರೀ ಭೂವರಾಹ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಸ್ವತಃ ವರಾಹ ದೇವರೇ ಧರಣಿ ದೇವಿಗೆ, ಅಂದರೆ ಭೂದೇವಿಗೆ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಭೂವರಾಹ ಅಷ್ಟೋತ್ತರ ಸ್ತವ ಅನ್ನುವ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ತಲಾ 108 ಬಾರಿ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಶ್ರದ್ಧೆ ಮತ್ತು ನಂಬಿಕೆಯಿಂದ ಕೇಳಿದ್ರೆ ಸರ್ವ ವೇದ ಪಾರಾಯಣ ಮಾಡಿದಕ್ಕಿಂತ ಅಧಿಕ ಪುಣ್ಯ ಫಲ ಸಿಗ್ತದೆ. ಆನಂದವು ಜೀವನದಲ್ಲಿ ತುಂಬಿ ತುಳುಕ್ತದೆ. ಶ್ರೀ ಅಂದರೆ ಸಿರಿ ಸಂಪತ್ತು ಹಾಗೂ ವೈಭವ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಜಮೀನಿನ ವಿವಾದ ಅಂತ್ಯಗೊಳ್ಳುತ್ತದೆ. ಸಕಲ ಕಷ್ಟ ಹಾಗೂ ದುಃಖಗಳು ಶೀಘ್ರದಲ್ಲಿ ಪರಿಹಾರವಾಗುತ್ತವೆ. ದುರದೃಷ್ಟ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಸಮೃದ್ಧಿ ದೊರೆಯುತ್ತದೆ. ಇದು ತುಂಬಾ ಅಂದ್ರೆ ತುಂಬಾ ಶಕ್ತಿಶಾಲಿ ದಿನ. ಹಾಗಾಗಿ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಎರಡೂ ಹೊತ್ತು ಈ ಮಂತ್ರವನ್ನು ತಪ್ಪದೇ ಕೇಳಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಭೂವರಾಹ ದೇವರನ್ನು ಸ್ಮರಿಸಿಕೊಳ್ಳಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ವೇಲಾಯುಧ ಯಾರ ರೂಪ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ಮಹಾಕಾಳಿ ತಾಯಿಯ ರೂಪ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಉಮಾಶಂಕರಿ. ಉಮಾಶಂಕರಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ. ನಾಸಾ ಎಂದರೇನು? ಎ ಕಣ್ಣು, ಬಿ ಕಿವಿ, ಸಿ ನಾಲಿಗೆ, ಡಿ ಮೂಗು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಭೂವರಾಹ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಭೂವರಾಹಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನಿಮಗೆ ನಿಮ್ಮ ಜೀವನದಲ್ಲಿ ವ್ಯಾಪಾರ ಅಥವಾ ಸಂತಾನ ಅಥವಾ ಕೋರ್ಟ್ ಅಥವಾ ವಿವಾಹ ಅಥವಾ ಆರೋಗ್ಯ ಮುಂತಾದ ಸಮಸ್ಯೆಗಳು ಇದ್ದರೆ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರ ಜ್ಯೋತಿಷ್ಯಾಲಯದ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯ ಗುರುಗಳನ್ನು ಸ್ಕ್ರೀನಲ್ಲಿ ಕಾಣಿಸುತ್ತಿರುವ ನಂಬರ್ ಮೂಲಕ ಸಂಪರ್ಕಿಸಿ ಮತ್ತು ದಿವ್ಯ ಮಾರ್ಗದ ಮೂಲಕ ಪರಿಹಾರವನ್ನು ಕಂಡುಕೊಳ್ಳಿ. ಸರ್ವವೇದಾಧಿಕಂ ಪುಣ್ಯಂ ವರಾಹಸ್ಯ ಮಹಾತ್ಮನಃ ಆನಂದವನಗೋ ದಿವ್ಯೋ ಬ್ರಹ್ಮನಾಸಾ ಸಮುದ್ಭವಃ ಸರ್ವಲೋಕಪತಿಃ ಶ್ರೀಮಾನ್ ಶ್ರೀಮುಷ್ಲೇಶಃ ಶುಭೇಕ್ಷಣಃ. ಸರ್ವವೇದಾಧಿಕಂ ಪುಣ್ಯಂ ವರಾಹಸ್ಯ ಮಹಾತ್ಮನಃ ಆನಂದವನಗೋ ದಿವ್ಯೋ ಬ್ರಹ್ಮನಾಸಾ ಸಮುದ್ಭವಃ ಸರ್ವಲೋಕಪತಿಃ ಶ್ರೀಮಾನ್ ಶ್ರೀಮುಷ್ಲೇಶಃ ಶುಭೇಕ್ಷಣಃ. ಸರ್ವವೇದಾಧಿಕಂ ಪುಣ್ಯಂ ವರಾಹಸ್ಯ ಮಹಾತ್ಮನಃ ಆನಂದವನಗೋ ದಿವ್ಯೋ ಬ್ರಹ್ಮನಾಸಾ ಸಮುದ್ಭವಃ ಸರ್ವಲೋಕಪತಿಃ ಶ್ರೀಮಾನ್ ಶ್ರೀಮುಷ್ಲೇಶಃ ಶುಭೇಕ್ಷಣಃ. ಸರ್ವವೇದಾಧಿಕಂ ಪುಣ್ಯಂ ವರಾಹಸ್ಯ ಮಹಾತ್ಮನಃ ಆನಂದವನಗೋ ದಿವ್ಯೋ ಬ್ರಹ್ಮನಾಸಾ ಸಮುದ್ಭವಃ ಸರ್ವಲೋಕಪತಿಃ ಶ್ರೀಮಾನ್ ಶ್ರೀಮುಷ್ಲೇಶಃ ಶುಭೇಕ್ಷಣಃ. ಸರ್ವವೇದಾಧಿಕಂ ಪುಣ್ಯಂ ವರಾಹಸ್ಯ ಮಹಾತ್ಮನಃ ಆನಂದವನಗೋ ದಿವ್ಯೋ ಬ್ರಹ್ಮನಾಸಾ ಸಮುದ್ಭವಃ ಸರ್ವಲೋಕಪತಿಃ ಶ್ರೀಮಾನ್ ಶ್ರೀಮುಷ್ಲೇಶಃ ಶುಭೇಕ್ಷಣಃ. ಸರ್ವವೇದಾಧಿಕಂ ಪುಣ್ಯಂ ವರಾಹಸ್ಯ ಮಹಾತ್ಮನಃ ಆನಂದವನಗೋ ದಿವ್ಯೋ ಬ್ರಹ್ಮನಾಸಾ ಸಮುದ್ಭವಃ ಸರ್ವಲೋಕಪತಿಃ ಶ್ರೀಮಾನ್ ಶ್ರೀಮುಷ್ಲೇಶಃ ಶುಭೇಕ್ಷಣಃ. ಸರ್ವವೇದಾಧಿಕಂ ಪುಣ್ಯಂ. वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं। वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं। वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं। वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः। सर्ववेदाधिकं पुण्यं वराहस्य महात्मनः। आनन्दवनगो दिव्यो ब्रह्मनासा समुद्भवः। सर्वलोकपतिः श्रीमान् श्रीमुश्लेषः शुभेक्षणः।